हरी ओम छात्रा अस्माकं पाठ्यपुस्तके सूक्तिसुधा तथा युग्ममाला एते पाठे कंठस्थीकरणार्थं विद्येते तेन स्वरूपेण चित्रकाव्यम् इति त्रयोदशः पाठः अपि कण्ठस्थीकरणार्थम् अस्ति अतः वयम् अस्य गायनं कुर्मः एतस्य पाठस्य आधारितम् अन्वयपूर्तिं कुरुत इति प्रश्नाः न आगमिष्यन्ति अतः सुकरः अस्ति अध्ययनमस्य अद्य केवलं कण्ठस्थीकुरणं कुर्वन्तु अहं प्रथमः श्लोकः गायामि अधुना पश्यन्तु कन् सञ्जघानकृष्णः काशीतलवाहिनी गङ्गा केदारपोषणरताः कम्बलवन्तं न बाधते शीतम् द्वितीयः श्लोकः रे, रे चातकसावधानमनसा मित्रक्षणं श्रूयताम् अम्भोदा बहवोऽपि सन्ति गगने सर्वेपि नैतादृशाः केचिद्वृष्टिभिराद्रयन्ति वसुधां केचिद्वृष्टिभिराद्रयन्ति वसुधां गर्जन्ति केचिद वृथा यं यं पश्यसि तस्य तस्य पुरतो मा ब्रूहि दीनं वचः तृतीयः श्लोकः वैद्यराजनमस्तुभ्यं यमराजसहोदर यमस्तु हरति प्राणान् प्राणान् धनानि च चतुर्थः श्लोकः राक्षसेभ्यः सुतां हृत्वा जनकस्य पुरीं ययौ अत्र कर्तृपदं गुप्तं यो जानाति स पण्डितः पञ्चमः श्लोकः अयं न भक्तो न च पूजको वा घण्टां स्वयं नादयते तथापि धनं जनेभ्यः किल याचतेयं न याचको वा न च निर्धनो वा षष्ठः श्लोकः रामाभिषेके जलमाहरन्त्या हस्तात् स्रुतो हेमघटो युवत्याः सोपानमार्गेण करोति शब्दं ठं ठं ठठं ठं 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 ठः अन्तिमः सप्तमः श्लोकः भिक्षुः क्वास्ति बलेर्मखे पशुपतिः किं नास्त्यसौ गोकुले मुग्धे पन्नगभूषणः सखि सदा शेते च तस्योपरि आर्ये मुञ्चविषादमाशु कमले नाहं प्रकृत्याचला चेत्थं वै गिरिजासमुद्रसुतयोः तयोः सम्भाषणं पातु अनेन प्रकारेण युग्ममाला तथा चित्रकाव्यम् अस्य पाठस्य कण्ठस्थीकरणम् अद्य एव कुर्वन्तु अद्यतनीयः समयः केवलं कण्ठस्थीकरणार्थं यच्छन्तु अस्ति अस्माक अद्यतनी अभ्यास धन्यवाद हा।